शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। यस्य द्वैव्रतवक्त्रात्या पारिखद्या वर्षशतं विघ्ननिघन्ति सततं विश्वक्सेनं तमाशयदाव्यासं वजीरनप्तारं शक्ते पौत्रकल्मकम् पराशरात्मजं वन्दे सुगतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्मसंसारबन्धात् विमुच्यते नमः तस्मै विष्णवे प्रविष्णवे। ॐ नमो विष्णवे प्रविष्णवे। ॐ श्री वैशम्पायन उवाच। श्रुत्वा धर्मान् शेषेण पावनानि च सर्वदा युधिष्ठिरा शान्तनवं पुनरेवाव्यभासत। युधिष्ठिरा उवाच किमेकं देवत्वं लोके किं वा व्यकं परायणम् अस्तुवन्तः कं कमर्चन्तः प्राप्नुर्मानवा शुभम्। को धर्मः सर्वधर्माणां भवता परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्मोवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तवन्नां सहस्रेण पुरुषशतोत्थिता तमेव चार्चन् नित्यं भक्त्या कृष्मभ्यं ध्यानस्तुवन्मसयन् सहस्मान् तमेव च। यनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षमस्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञा लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वोद्भवोद्भवं परमं यो महत्तेजा परमं यो महत्तपः परमं यो महद्ब्रह्म परमं या प्रायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं देवत्वं देवत्वं च देवत्वं देवतानां च भूतानां यो वयः पिता यस्य सर्वाणि भूतानि भवन्त्यादियुगागमे। यस्मिन्नस्य प्रलयं यान्ति पुनरेव युगक्षयः तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णूनां सत्यं येषिणुपाभयापमयानि नामानि गौणानि विख्यातानि महात्मनः। ऋषिभिः परिकृतानि तानि वक्ष्यामि भूतये ऋषीणां सहस्रस्य वेदव्यासो महामुनिः छन्दोपनुष्टुप् तथा देवो भगवान् देवकीसुतः। अमृतांशोद्भवो बीजं शक्तिर्देवकीनन्दना त्रिसामा हृदयं तस्य शान्त्यर्थे विनियुज्यते। विष्णुं विष्णुं महाजिष्णुं प्रविष्णुं महेश्वरम् अनेकरूपदैत्यानां नमामि पुरुषोत्तमम्। ॐ अस्य श्रीविष्णोर्दिव्यसहस्रनाम स्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् निरेखि अनुष्टुप्छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवतामृतांशोद्भवो महानुरिति बीजं मा देवकी नन्दना श्रेष्ठेति शक्ति उद्भवा क्षोभनो देव इति परमो मन्त्र। शङ्खभृन्नन्दकी चक्रिति कीलकं गाय सारङ्गधन्वगदाधर इत्यस्त्रं रथाङ्गपाणि रक्षोभ्य इति नेत्रं निसामा कृतसामेति कवचं आनन्दं परब्रह्मेति योनिऋतुषु दर्शना काला इति दिग्बन्धः श्रीविश्वरूपा इति ध्यानं श्रीमहाविष्णुं इत्यते स्तोत्रं जपे विनियोगः। शान्तः क्षीरोदन्वत्प्रदेशे सशुचिमणिविलसत् सैकतैर्मौक्तिकानां मालाकृप्तासनस्थः स्फटिकमणिनैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैर्दभ्रैरूपपरिविरचितैर्मुक्तव्यूखवर्षैः आनन्देन पुनीयादरीनलिन् गदा शङ्खपाणिर्मुकुन्दः भूपादो यस्य नाभिर्वियदसूर्निलश्चन्द्र सूर्यो च नेत्रैः कर्णावासा शिरोद्योर्मुखमपि दहनो यस्य वास्तते मोदि अन्तःस्थं यस्य विश्वं सुरनरखगो गोभोगिगन्धर्वदैत्यैः चिरं रम्यते तं त्रिभुवनं वपुगं विष्णुमिशं नमामि। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं शिवशङ्कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डिकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रसकिरीटिकुण्डलं सपेतवत्सं शरीरोहेक्षणं सारवक्षस्थलकौस्तुभं श्रियं नमामि विष्णुं शीर्षां चतुर्भुजां छायां परिजातस्य हेमसिंहासनोपरि आसीनम्बोदश्यामं श्याममायताक्षमलङ्कृतम् चन्द्रानं चतुर्बाहुं शिवसाङ्कितं वक्षसं सत्यमाभाभ्यां सहितं कृष्णमाश्रये विश्वं विष्णुवट्कारो भूतभव्य भवत्प्रभो भूतकृद्भूतभेदभावो भूतात्मा भूतभावना भूतात्मा परमात्मा च मुक्तानां परमागति अभया पुरुषसाक्षी क्षेत्रज्ञो अक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नासिंहबभूषिमानि केशवः पुरुषोत्तमः सर्वसर्वशिवः स्थानुभूधारिणी भूतातिर्निधिरव्यया शम्भवनो वावनो भर्ता प्रभुः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो हृषिकेशः पद्मनाभो अमरप्रभो विश्वकर्मा मनुस्रष्टा अष्टवेष्ट अष्टवीरो ध्रुवः आग्रया शाश्वता कृष्णो लोहिताक्ष प्रतर्दनः पुरोहितककुब्धाम पवित्रं मङ्गलं परमं ईशानः प्राणदा प्राणो ज्येष्ठा श्रेष्ठा प्रजापतिरन्यगर्भो भूगर्भो माधवो मधुसूदनः स्वरो विक्रमी धन्नभि मेधावी विक्रमाक्रमानुतमो दुराधर्ष कृतज्ञ कीर्तिरात्मवान् स्वेषा शरणं शर्मभीश्वरेता प्रजावा सन्मुसरो व्याला प्रत्यय सर्व दर्शना अज सर्वेश्वरा सिद्धा सिद्धर सर्वाधिरच्युता विघा कपिरम्यात्मा सर्वयोगी विनिश्चितः वसुरवसुम्ना सत्य सत्य समात्मा संहिता समा अमोघा पुण्डिकाक्षो विकर्मा वृखाकृति रुद्रो बहुशिरा बभ्रुर्विश्वयोनि शुचिश्रवा अमृतांशाश्वतस्थानुवरारोहो महातपा सर्वगा सर्विद्भानुर्विश्वक्षेणो जनार्दना वेदो वेदविद्व्यङ्गो वेदाङ्गो वेदवित्कवि लोकाध्यक्षा सुराध्यक्षा धर्माध्यक्षा किता किता चतुरात्मा चतुर्भ्यो चतुर्दष्टा चतुर्भुजा राजेष्णुं भोजनं भोक्ता चैनु जगदादिदा अनघो विजयो जेता विश्वयोनिं पुनर्वसु उपेन्द्रो वामना प्रासु अमोघशुचिरूर्जिता इन्द्रियसङ्ग्रह सर्गोदितात्मा नियमो यमा वेद्यो वेद्य सदा योगी वीरा माधवो मधु अतीन्द्रयो महामायो महोत्साहो महाबला महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशा वपुषिमान्यमे आत्मा मादिका महेश्वासो मयिवता श्रीनिवास सतां गति अनिरुद्धासुरानन्दो गोविन्दो गोविदां पति मरिचेदाम्नो हंसा सुपर्णो भुजगोत्तमा हिरण्यनाभा सुतपा पद्मनाभा प्रजाभयमेतु सर्दिका सिंहासन्धाता सन्धिमानैतिरा अजो दुर्मसना शास्ता विश्वात्मा सुरारिया गुरु गुरुतमो धामा सत्य सत्य पराक्रमा निवेशो निवेद अगौरिवासपतिरुदारै आग्रणी ग्रामणि श्रीमान् न्यायो नेता समीरना सहस्रमुदा विस्मात्मा सहस्रासात्वाता आवर्तनो निवृतात्मा समवृता प्रमदनः सर्वधरो वर्णिनलिलोधर्नि ददातु प्रसादा प्रसन्नात्मा विश्वधेग विश्वभोग विभो सत्कर्ता सत्कृता साधु जानु नारायणो नरः असंख्यो परमात्मा विशिष्ट शिष्ट क्रेचु सिद्धार्थ सिद्ध संकल्प सिद्धिदा सिद्धि साधना वृगाहि वृकभो विष्णु वृकपर्वा वृकोदरा वर्धनो वर्धमान च विविक्ता श्रुतिसागरा सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसु अनेकरूपा बृहद्रूपा शिविष्टा प्रकाशनो ज्योतितिथि द्युतिधरा प्रकाशात्मा प्रताप नरिता स्फुटाक्षरो मन्त्रचन्द्रासु भास्कर द्युति अमृतांशु अमृतांशु बबोधभानु शतबिन्दु सुरेश्वर ओगदं जगत सेतु सत्य सत्य दारु पराक्रम। भवद्वाभ्या भवन्नाथा भवना भवनो नला कामः कामकेतकान्ता कामा कामप्रदा प्रभुयुगादयुगावर्तो नेकमायो महासना न देशो व्यक्तरूप स सहजचेत अनन्तचेता इष्टो विशेषसे गण्डिनो कोविका क्रोधा क्रोधकेतकर्ता विशोभाहुर्मयिधर अच्युता प्रतिता प्राण प्रान्तो वास्वानुजा अपां निधिरष्टान् भ्रमता प्रतिष्ठिता स्कन्दस्कन्धरो दुर्यो वर्धो वायुवाना वासुदेवो वृद्वानुरादिदेवः पुरन्दर अशोकस्तारं तारा सुरा सौरी शनेश्वरा अनुकूला सदा व्रता पद्मी पद्मनिवेक्षणा पद्मनाभो अर्विदाक्षदा पद्मगर्भा शरीरवृता महर्धिरिदो वृदात्मा माक्षोकरुर्धजा अतुला सर्वो भीमा समज्ञो हविर्हरि सर्वलक्षण लक्षणयो लक्ष्मीवान् समन्तिञ्जया वीक्षरो रोहितो मार्गो हेतु दामोदरः सः महेधरो महाभागो वेगवानिमिदासना उद्भव शोभनो देवासे गर्भः परमेश्वरा कर्णं कर्णं कर्ता विकर्ता गहनो गुहा व्यवसाय व्यवस्थाना सन्ताना दानदो ध्रुवा प्रति परमस्पष्ट तुष्टा पुष्ट सुवेक्षणा रामो विरामो विरतो मार्गो नयो नयो नयः वीरा शक्तिमतां श्रेष्ठो धर्मो धर्मविरुत्तमः वैकुण्ठा पुरुषा प्राणा प्रान्ता प्रणवापितो हिरण्यगर्भा सन्नो वायुतो वायुरधो सदा ऋतो सुदर्शना काला परमेष्टि परिग्रह उग्रा सन्मृतर दक्षो विश्रामो विश्वदक्षिणा विस्तारस्थावरतानो प्रमाणं विद्मं व्यमार्थो महाकोशो महाभोगो महाधना अनिवेनाष्टवेष्टो भूधर्मिपो महामका न तत्र नेमे न तत्रेशमायज्ञेयमेधसा क्रतुशतं शतां गते सर्वदेव्योऽर्था सर्वज्ञो श्रियान्मुत्तमा सुव्रता सुमुखा सूक्ष्मा सुघोषा सुखदा सुहेता मनोहरो जितगोर्धो वीरबाहुर्विदारणस्वापनो व्यापी नैकात्मा नैककर्मकृता वत्सलो वत्सोरत्निरथगर्भोधनेश्वरः धर्मकुधर्मे धर्मे तदक्षरमक्षरम् अविज्ञातो सहस्रान्तो विधाता कितलक्षणा गभस्ति नेमे सत्त्वत्वलिङ्गो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवेद्गुरु उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातना तैर्बोधविरुद्भोक्ता कपीन्द्रो भूरि दक्षिणा सोमपो अमृतव सोमा गुरुजि नमो सत्तमः विनयो जय सत्यसन्धोदसार सात्मतां पते जीवो विन्यासाक्षी मुकुन्दो अमितविक्रम अम्बो निधिरन्तात्मा महोदधि सोऽनन्तकः सयोऽनन्तकः। ॐ अजो महारय स्वभाव्योजितामिता प्रमोदन आनन्दनो नन्दनो नन्दा सत्यधर्मा त्रिविक्रमा महर्षि कपिलाचार्य कृतज्ञ मेदिनीपतिः त्रिपदशताक्षो महासेङ्गकितात्किता महावराहो गोविन्दो सुखेन कङ्कणाङ्गति गम्भीरो गहनो गुप्तचक्रगदाधरा वेदा स्वाङ्गो चेता कृष्णा सङ्कर्ष्णो च्युता वरुणो वारुणो वृक्षा वृक्षाक्षो मावना भगवान् भगानन्दी वनमाली हलायुधा आदित्यो ज्योतिरादित्या सयनुगति सत्तमा सुधर्मा कण्ठपरुदारुणो द्रविणो द्रविणप्रदा दिविस्प्रीक सर्वदिग्व्यासो वासुपतयो निदाते सामा साङ्गा सामा निर्वाणं वेदं वेदका सन्ध्याङ्के समा शान्तो निष्ठा शान्तिप्रायणम् शुभाङ्गा शान्तिदा सदा कुमुदा कुबलेशया गोहितो गोपतिर्गोप्ता वृगवाग्रो वृगप्रिया अनिवर्ते निवृतात्मा सञ्जय वाचिं क्री शिवा शिवक्षा शिवासा शिवते श्रीमताम्बरा सीता सीता श्रीनिवासा श्रीनिधि श्रीविभावना श्रीधरा श्रीकराश्रया श्रीमालोकत्रयाश्रया स्वक्षा स्वङ्गा सदानन्दो नन्दिर्ज्योति गणेश्वरा विरिदात्मा विधेयात्मा सत्कीर्तिन संशय मुदेर्नां सर्वचक्षुर्निशा शाश्वतो स्थिरा भूषयो भूषणो भूतिर्विशोकिशोकनाशना अर्चिकमाञ्चि कुम्भो विशुद्धात्मा विशोधना निरुद्धो प्रतिरथा प्रद्युम्नमिद् विक्रमा कालनेमिनीया वीरा शूरा सौरी जनेश्वरा त्रिलोकात्मा त्रिलोकेशा केशवा केशिया हरि काम देवा काम बाला कामे कान्ता कितागमा निदेश विष्णु वीरो अनन्तो धनञ्जया ब्रह्मणयो ब्रह्मकित् ब्रह्मा ब्रह्म विवर्धना ब्रह्मवेद ब्रह्मणो ब्रह्मी ब्राह्मज्ञो ब्राह्मण प्रिया महाकर्मा महाकर्मो महाकर्मा महातेजा महोरगा महाकर्तुर्महायज्वा महायज्ञो महाहवे स्तव्यास्तव प्रिया स्तव्यास्तव प्रिया अस्तव्यास्तव प्रिया स्तोतमस्तुते स्तुता स्तुतारणप्रिया पूर्णा पुण्यता पुण्यकीर्ति नामया मनोजवस्तिकतो वसुरेता वसुपदा वसुपदो वासुदेव वसुवसुम्ना हवि। सद्गते सद्गते सत्ता सद्भूते सत्प्रायण सुसेनो यदुश्रेष्ठा सन्निवासा सुयामुना भूता वासो वासुदेवा सर्वासु निलयो नला दर्पा दर्पतो दीप्तो दुर्धरो ताप्राजिता विश्वमूर्ति महामूर्ति दीप्तमूर्ति मूर्तिमाननेकमूर्तिरव्यक्ता सतमूर्ति सदानना एकोनेका सवाक्यं यत्पदमनुत्तमं लोकबन्धु लोकनाथो माधवो भक्तवत्सला सुवर्णवर्णो हेमाङ्गो वराङ्गनानाङ्गदे वीरा विस्मा शून्यो दिदाशिवश्चला अमानि मान्दो मान्यो लोकस्वामी त्रिलोकद्विका सुमेधा मेधुधन्य सत्यमेधाधराधरा न्यजो विको द्युतिधरा सर्वसस्मिताम्बरा प्रग्रहो न्यग्रो व्यग्रो न्यग्सिन्धो गदाग्रजा चतुर्मुखी चतुर्बाहु चतुर्भ्यो चतुर्गति चतुरात्मा चतुर्भाव चतुर्भेद विधे पाता समावृतो निवृतात्मा दुर्जयो दुरतिकर्लमः क्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्या शुभाङ्गो लोकसारङ्गस्वन्तो वर्धना इन्द्रकर्मा महाकर्मा किदकर्मा किदागमा उद्भवा सुन्दरा सुन्दो रत्नावा सुलोचना अर्को वासने सिंहे जयन्त सर्वे जयि सुवर्णबिन्दुरक्षेभ्यो सर्वागीश्वरेश्वरा मायुर्दो मागर्तो महाभूतो महानिधे मदा कुन्दरा कुन्दा पर्जनयो पवनो नीला अमृतांशो अमृतबभू सर्वज्ञ सर्वतो मुखा सुलभा सुपता सिद्धा शत्रुजितापनः अनुग्रोदुम्बरो स्वतचारुण निकुन्दन आचार्य सप्तजीवा सप्तेदा सप्तवाहना मूर्तेन गोचिन्तो वैकृत वैनासनानुव्यक्ति गुणभिर्निर्गुणो महाना अदित्या स्वादित्या स्वास्य वंशो वंशवर्धना भारवीर्कदिता योगी योगी स सर्वकामदा श्रवणा श्रवणा चामा सुवर्णो वायुवाना धनुर्धरो धनुर्वेदो दण्डो दम्यता दमा व्राजिता सर्वतो नियन्ता नियमो यमा सद्वान् सात्विका सत्य सत्य धर्मरायणा विव्राय प्रियारोर्व्रिया यद्यपेति वदना विहास गति ज्योतिर्रुचियोग्रविभोरविर्न सूर्य सविता रविलोचना अनन्तो अनन्ताहूत भोगभोक्ता सुगदो देकगुरुनेकदोऽग्रजा अनिवेन सामति लोकानिदान समनमद्भुता सनातन सनातन तमा कपिला कपिरभ्यया स्वतिदा स्वति के स्वति स्वति भुक् स्वति दक्षिणा अरोधा कुण्डली चक्री विक्रमी शासना शब्दादिगा सप्तशिशिरा सर्वरिकरा अकुर्रा बेसलो दक्षो दक्षिणा जमीनाम्बरा विद्वत्तमो विद्वया पुण्यश्रवण कीर्तना दुस्तारो दुष्कीर्तिया मुन्यो दुःस्वप्ननाशना विरारक्षणा सन्तो जीवना पर्यवस्थिता अनन्तरूपो अनन्तश्रीजितमन्योर्वयापः चतुरथो गम्भीरात्मा विदिशो व्याधिशो दिशा अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदा जन्नो जन्मादे भीमो भीम पराक्रमा आदा निलयो दाता पुष्पासा प्रजाग्र उद्भगा सद्वदाचार प्रान्दा प्रणव पुनः मानं प्राणनिलया प्राणवेद प्राणजीवना तत्त्वं तत्त्वविदेकात्मा जन्मे तु जरातिगा पूर्वतारा सविता प्रपितामा यज्ञो यज्ञपति यज्ञा यज्ञाङ्गो यज्ञवाना यज्ञकृति यज्ञ यज्ञभोग्य साधना यज्ञाङ्कितज्ञ गुह्यमन्नाद यज्ञान्तकृतज्ञ गुह्यन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैकानसामिगायना देवकिनन्दन तथा पापविनाशना शङ्खभृङ्गनन्दके च क्रीडारङ्गधन्वागदाधरा रताङ्गवाणी रक्षोभ्या सर्वर्णायुधा वनमाले करदे सारङ्गे सङ्गे चक्रे च नन्दके श्रीमन्नारायणो विष्णु वासुदेवो अभिरक्षतु। भीष्मोवाच इदं कीर्तनीयस्य केशवस्य महात्मना नाम्नां सहस्रं दिव्यानां शेषेण प्रकीर्तितं य इदं शृण्यानेदं चाभ्यर्कीर्तयत्ना शुभं प्राप्नुयात् किञ्चित् सोमुत्रैव च मानवः। वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्वधन समृद्धः स्यात् शूद्रसुखमाप्नुयात् धर्मादि प्राप्नुयात् धर्मार्थी चात्माप्नुयात् कामाप्नुयात् प्रजाति प्राप्नुयात् प्रजामां भक्तिमाने च य सदुत्थाय सुगतमानसा सहस्रं वासुदेवस्य नाम्नामेत्प्रकीर्तयेत् यसा प्राप्नोति विपुलं याति प्रधानमेव च। अचलां श्रियमाप्नोति स प्राप्नुनुत्तमं न व्ययं क्वचिदाप्नोति वीर्यं तेजसा विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्विता रोगातो मुचेद् रोगाद् बद्धो मुचेद् बन्धनात् भयान् मुचेद् वेततु मुचेतापनापदा दुर्गारत्यासुतपुरुषा ॐ रुषानुतमम सुवर्णां साधेन नित्यं भक्तिसमन्विता वासुदेवासयो मर्तयो वासुदेवपरायण। सर्वापि सदात्मा याति ब्रह्म सनातन मम सममति याना सदा भक्ति समन्विता योजितात्मसुखशान्ते सिद्धि ते स्मृति कीर्तिभिः न क्रोधो समाश्रम न लोभो न समामति। वन्दे कृतपुण्यानां भक्तानां पुरुषोत्तम देवचन्द्राग्नि सदा कङ्दिशोर्भूर्महोदधे वासुदेवस्यावीर्येण विधाति महात्मना ससुरासुरगन्धर्वयक्षोदराक्षसं जगद्वदेवतेदं कृष्णस्य सशास्त्रं महेन्द्राणि मनोबुद्धि सत्त्वं तेजो बलं धृतिः वासुदेवात्माकान्यां क्षेत्रं क्षेत्रज्ञ एव च सर्वागमनामाचारः प्रथमं परिकल्पय आचार प्रभो धर्मो धर्मो धर्मस्य प्रभुरच्युतारिषया पितराते महाभूतानि दातवः जङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा साङ्ख्यं विद्या सर्वादिकर्म च वेदाशास्त्राणि विज्ञानं सर्वं जनार्दनाथ एको विष्णुर्महाद्भुतं पृथग्भूतान्यकेशा त्रिलोकान् व्याप्य भूतात्मा भुक्तय विश्वगव्ययः एवमस्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेदैक्षेत् पुरुषाश्रयं प्राप्तुं सुखानि च विश्वेरमजं देवं जगतः कृपाव्यापमवयन्ते पुरुषाश्रमते यान्ति पराभवम् न ते यान्ति पराभवम्। ॐ अर्जुनवाच पद्मपत्रविशालाक्षा पद्मनाभासुरोत्तमं भक्तानामानुरक्तानां ताता भव जनार्दनं। श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छाति पाण्डवा सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुतमेव न संशयः। ॐ नमः व्यासुवाच वासनाद वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते श्रीवासुदेव नमोऽस्तु ते। ॐ नमः पार्वत्युवाच केनोपायेन लघुना विष्णूनां सहस्रकं पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छामि प्रभो। ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रानां तत्तुल्यं राम नाम वरानने राम नाम वराननम्। ॐ इति ब्रह्मोवाच नमस्त्वनन्ताय सहस्रमूर्ते सहस्रपादक्षिशिरोरुभावे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नमः। हरि ॐ नमः इति सञ्जय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवानितिर्मतिर्मम। श्रीभगवानुवाच अनन्ताय सचिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। आर्ता विखन्नः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः सङ्कीर्ते नारायणशब्दमात्रं विमुक्तदुःखा सुखिनो भवन्तु। हरि ओं नमः नमो भगवते वासुदेवाय नारायणाय च विद्महे वासुदेवाय च धीमहि तन्नो विष्णुः प्रचोदयात्।